श्री गुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। प्रथमाध्यायस्य तृतीये पादे अन्तिमम् अधिकरणम् आकृत्यधिकरणम्। आकृति शब्दस्य जातिः अर्थः। घटत्वं जातिः उच्यते किल, स एव अर्थः आकृति शब्दस्य अत्र अस्मिन् शास्त्रे। कुतः एवं विशिष्य उच्यते? आकृति शब्दस्य स्वरूपम् इत्यपि अर्थः वर्तते। न्यायशास्त्रे जातिः, आकृतिः, व्यक्तिः इति त्रयः पदार्थाः पृथक् पृथक् निरूप्यन्ते। उदाहरणतया घटत्वं जातिः इति चिन्तयतु। आकृतिः इत्युक्ते कः अर्थः? आकृति शब्दस्य पाद हस्त शरीर एतेषां मेलनं संयोगः यः अस्ति स एव आकृति बुद्धिं जनयति। इत्युक्ते पुत्तलिका वर्तते किल, बोम्मै इति उच्यते, टाय्स्। तत्र एवं चिन्तयन्तु, शरीरं केवलम् अस्ति, हस्तौ नस्तः, पादौ नस्तः, शिरः नास्ति इति चिन्तयतु। अधुना इदम् एकं स्वरूपम् इति वदन्ति वा? इदम् एकं शरीरस्य स्वरूपम् इति न वदन्ति। यावत् हस्तादीनां संयोगः क्रियते, पादादीनां शिरस्य वा, तदनन्तरम् एकं स्वरूपं भवति। आकृतिः स्वरूपम् अधुना सम्पन्नम् इति किल वदन्ति। तर्हि अत्र आकृति शब्दस्य सर्वावयव संयोगः यः अस्ति स एव संयोगः अर्थः। कुत्र एतत् सर्वं? न्यायादिशास्त्रे वा लोके वा? परन्तु अस्मिन् शास्त्रे आकृति शब्दस्य घटत्वं पटत्वम् इति या जातिः उच्यते स एव अर्थः। अतः स्पष्टम् इदं बुद्धौ स्थापनीयमस्ति। अत्र आकृत्यधिकरणम् उच्यते। पूर्वस्मिन् अधिकरणे लोकवेदाधिकरणे लोके ये शब्दाः ये च अर्थाः ते एव शब्दाः ते एव अर्थाः वेदेऽपि इति निरूपितम्। अतः नवमाधिकरणे यः विषयः शब्दविषयकः विचारः कृतः तदनन्तरं प्रसङ्गात् अधुना अर्थः कः इति विचार्यते। द्वितीयं वर्णकम् आरचयति। अस्य ग्रन्थकारस्य अभिप्रायानुसारम् इदं पृथक् न अधिकरणं, किन्तु एकस्मिन्नेव अधिकरणे द्वितीयं वर्णकं वर्तते। इदं तत्र श्लोकद्वयं पठितं वर्तते। व्यक्तिर्व्रीह्यादिशब्दार्थः आकृतिर्वा क्रियान्वयात् व्यक्तिर्व्युत्पत्तिवेलायाम् आकृत्यासोपलक्ष्यते शक्तिग्रहादियुक्तिभ्यः अर्थतोचित क्रियापर्यवसानाय व्यक्तिस्तत्रोपलक्ष्यताम्। व्रीहीन् अवहन्ति, पशुम् आलभेत, गामानय, ब्राह्मणः न हन्तव्यः इत्यादि प्रयोगेषु व्रीह्यादि शब्दानां व्यक्तिः अर्थः। सिद्धान्तिना शब्दस्य अर्थः जातिः इति वक्ष्यते अग्रे। तस्य खण्डनं कर्तुं प्रवृत्तः पूर्वपक्षी एवं कथयति। व्रीहीन् अवहन्ति इति वाक्यम्। अनेन वाक्येन व्रीह्युद्देशेण अवहननं विधीयते। पश्यन्तु, अत्र व्रीहि शब्दस्य यदि व्रीहित्वं जातिः अर्थः सिद्धान्तानुसारेण, तर्हि तत्र अवहनन विधानं शक्यते न वा? नास्ति, नैव शक्यते, न शक्यते। तद्द्रव्यं नास्ति इति कृत्वा न शक्यते। एवमेव पशुम् आलभेत इति वर्तते। आलभनं नाम स्पर्शः अथवा तत्रैव यागस्यापि अनेन शब्देन प्रतीतिः भवति इति शास्त्रे निरूप्यते। यत्किमपि भवतु, स्पर्शः वा भवतु, यागः वा भवतु, द्रव्यत्यागः इति वा।
स्पर्शः इत्येव अधुना चिन्त्यतां, क्लेशो नास्ति। पशुमालभेत इत्यत्र पशुशब्दस्य पशुत्वम् अर्थः चेत् तस्य स्पर्शनं भवितुमर्हति वा? नैव भवितुमर्हति, द्रव्यं नास्ति इति कृत्वा। एवमेव गाम् आनय इत्यत्र आनयनं गवि सम्भवति वा, क्रियाकर्मत्वं गवि सम्भवति वा, गोत्रे सम्भवति वा? कुत्र सम्भवति? आनयन कर्म, आनयन क्रियाकर्मत्वम्। आनय इति कश्चन वदति चेत् गाम् आनेतुं शक्यते वा अथवा जातिं किम् आनेतुं शक्यते? गामेव। गवि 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 एव सम्भवति, गामेव आनेतुं शक्यते इति अस्ति किल? तर्हि एत ब्राह्मणः न हन्तव्यः। हननं कस्य सम्भवति? ब्राह्मणत्वजाते भवति वा? ब्राह्मणत्वं तु नित्यं वर्तते, जातिः। अतः तस्य हननं, ताडनं वा हननं वा नैव सम्भवति। तर्हि एतादृशस्थले प्रयोगे स्पष्टम् अवगम्यते व्यक्तिः एव शब्दार्थः इति। इति कः वदति? पूर्वपक्षी वदति। व्रीहि न वहन्ति पशुमालभेत गामानय ब्राह्मणो न हन्तव्यः इत्यादि प्रयोगेषु व्रीह्यादि शब्दानां व्यक्तिः अर्थः। कुतः? अधुना अस्माभिः सः विषयः कुतः इति दृष्टः एव। अवहरणादि क्रियाभिः व्यक्तेः अन्वेतुं शक्यत्वात् क्रियान्वयः व्यक्तेः एव सम्भवति, न तु जातेः। शक्यत्वात् न हि आकृतिः अवहन्तुम् आलब्धुम् आनेतुं वा योग्या। आकृतिः जातिः न आनेतुं योग्या, न वा हन्तुं योग्या। अर्थः गृहीतः किल? गृहीतः। ननु आनन्त्य व्यभिचाराभ्यां न व्यक्तौ व्युत्पत्तिः सम्भवति। पश्यन्तु, एतावता पूर्वपक्षी स्वकीयं मतं स्थापितवान् अस्ति, अथापि सिद्धान्तिपक्षतः कश्चन प्रश्नः भवेत्। कः प्रश्नः? व्यक्तेः आनन्त्यं वर्तते, अर्थात् गोशब्दस्य गौः अर्थः व्यक्तिः अर्थः चेत् व्यक्तयः अनेके वर्तन्ते। अनेकाः वर्तन्ते, एवमपि प्रयोगः भवति। तर्हि पश्यन्तु, अहं मम पार्श्वे कश्चन शिष्यः वर्तते, तम् एवं बोधयामि। किमिति? गोशब्दस्य पुरतः यः वर्तते पदार्थः स एव अर्थः इति बोधयामि। सः किं गृह्णाति? गोशब्दस्य अयं पदार्थः अर्थः इति गृह्णाति। परन्तु अन्यत्र गत्वा गृहे दृष्टां तत्सदृशीं वा अन्यत्र पुनः पश्यति। तदानीं गौः इयम् इति वदति। तत् कथं वक्तुं शक्यते तेन? तेन तु गृहे विद्यमाना एव गौः दृष्टा, तत्रैव शक्तिग्रहः अपि तस्य उत्पन्ना। तर्हि अधुना अन्यत्र उद्याने वा अन्यत्र वा या गौः दृष्टा सा गोपदशक्या इति कथं सः गृह्णाति? वस्तुगत्या व्यक्तौ शक्तिः इति येन अङ्गीक्रियते तेषां मते किं भवति? मया अधुना यः गोशब्दः उच्चारितः तस्य अर्थः मम पुरतः विद्यमाना गौः। अनन्तरम् अग्रे अन्यः एव शब्दः भवेत् अन्यां गां व्यक्तिं बोधयितुं। कुतः? अर्थः व्यक्तिः भिद्यते, प्रत्येकं भिद्यते इति कृत्वा तद्बोधकः शब्दः अपि भिद्यते इति अङ्गीकर्तव्यम्। अर्थः गृहीतः वा? अभिप्रायः गृहीतः वा? नेट् కొంచెం కట్ అయిடுது எனக்கு இந்த விஷயம் ఏదో కాదులే वदामि पश्यन्तु, गोशब्दस्य यदि व्यक्तिः अर्थः, व्यक्तिस्तु प्रत्येकं भिन्नः एव किल भवति, भिन्ना एव किल भवति। कुतः व्यक्तिः भिन्ना इति उच्यते इति चेत् पश्यन्तु, मम पुरतः काचन गौः अस्ति, तस्याः उत्पादनार्थं केचन अवयवाः अपेक्षिताः। सम्यक् अस्ति वा?
कैश्चित् अवयवैः सा गौ उत्पन्ना, मम पुरतः या गौः अस्ति सा। एवं भवतां गृहे काचन गौः अस्ति, सा गौः एतदपेक्षया मद्गृहे विद्यमान गवापेक्षया भिन्ना न वा इति प्रश्नः। किम् उत्तरम्? एकमेव भिन्ना एव व्यक्तिः चेत् भिन्ना कथम् इति पश्यन्तु। मम गृहे या गौः अस्ति तस्याः उत्पादनार्थं ये अवयवाः वर्तन्ते तदपेक्षया भिन्न अवयवैः किल भवतां गृहे विद्यमाना गौः उत्पन्ना। अवयवभेदः वर्तते किल, तर्हि अवयवभेदे अवयविनः अपि भेदः, पशोः गोः अपि भेदः वर्तते भिन्न अवयवत्वात्, भिन्न अवयवजन्यत्वात्। तर्हि व्यक्तिभेदः स्पष्टः। अयं विषयः सम्यक् गृहीतः किल? एवं व्यक्तिभेदे सति अधुना अहं एनां दृष्ट्वा, मदीयां गां दृष्ट्वा गौः इति वदामि, पुनः भवतां गृहे विद्यमान गां दृष्ट्वा तदेव शब्दम् अहं वदामि चेदपि सः शब्दः भिन्नः भवति। इत्युक्ते व्यक्तिः अन्यः इति कृत्वा, व्यक्तिः अन्या एव किल अस्ति, अतः शब्दभेदः अपि आपद्येत। तर्हि किं भवति, शब्दार्थः यदि व्यक्तिः तर्हि अनेकव्यक्तीनां तत्र कल्पनं कर्तव्यम्। अर्थः गृहीतः वा, अभिप्रायः गृहीतः वा? यदि गोशब्दस्य गोत्वमर्थः तर्हि एतादृशक्लेशः न भवति। कुतः? गोत्वम् एकमेव सर्वत्र विद्यमानम्, व्यक्तिस्तु तथा नास्ति। अर्थः गृहीतः वा? गृहीतः। तदेव अत्र सिद्धान्तिपक्षतः पृच्छते इति कृत्वा पूर्वपक्षी स्वयं कथयति। इत्युक्ते एवं भवता उच्येत, तत् सम्यक् नास्ति इति। पश्यन्तु, ननु दोषद्वयम् उक्तम्। एकम् इदं तु आनन्त्यं, व्यक्तेः आनन्त्यम्, अनन्तता इत्यर्थः। जातिस्वीकारे तु एकमेव भवति इति भेदः। प्रथमः दोषः कः उक्तः? व्यक्तेः आनन्त्यम् इति एकः दोषः। अन्यः व्यभिचारः। इत्युक्ते गोशब्दस्य अधुना मया उच्चरितस्य पुरतः विद्यमाना गौः अर्थः व्यक्तिः, अन्यत्र तु तस्यैव शब्दस्य अन्यः अर्थः वक्तव्यः। यदि शब्दः समानः इति उच्यते, सर्वत्रापि गोशब्दः समानः एव इति कथयति पूर्वपक्षी, तदानीमपि कश्चन दोषः। कः दोषः? व्यभिचारः। व्यभिचारः इत्युक्ते कः अभिप्रायः? अधुना गोशब्दः मदीयां गां वक्ति, अन्यत्र तु अन्यस्य अन्यां व्यक्तिं वदति। तर्हि एकः एव शब्दः अन्यत्र अन्यमर्थं बोधयति, अन्यत्र तु इत्युक्ते देशान्तरे तु अन्यां व्यक्तिं बोधयति। तर्हि एकः एव शब्दः एकां व्यक्तिं न बोधयति, तत्र तत्र विद्यमानां भिन्नां व्यक्तिं बोधयति इति कृत्वा नियतसम्बन्धः नास्ति शब्द अर्थयोः। तर्हि व्यभिचारः। अयं शब्दः येनामपि गां बोधयति, अन्यामपि बोधयति इति व्यभिचारः। यथा अस्माभिः हेत्वाभासस्थले एकः एव हेतुः साध्याधिकरणे वन्यधिकरणेपि वर्तते, तदभावाधिकरणेपि अस्ति चेत् तदानीं सः हेतुः व्यभिचरितः इति किल उच्यते। पर्वतः वह्निमान् प्रमेयत्वात् इत्युच्यते चेत् प्रमेयत्वरूपहेतुः वन्यधिकरणे पर्वतेऽपि अस्ति, महानसादोऽपि अस्ति, एवं वन्यभावाधिकरणे ह्रदेऽपि अस्ति इति कृत्वा अयं प्रमेयत्वरूपहेतुः व्यभिचरितः, व्यभिचारी अस्ति इति पठ्यते किल। तद्वदेव अत्रापि एषः गोशब्दः येनामपि व्यक्तिं बोधयति, तद्भिन्नामपि व्यक्तिं बोधयति।
सम्बन्धकुक्षौ ये अनेन अर्थेन सह अपि सम्बद्धं वर्तते इदं पदम् अन्येन अर्थेन अपि अन्येन अर्थेन इत्युक्ते भिन्नव्यक्ति सम्बन्धः अपि तस्य शब्दस्य गोशब्दस्य वर्तते इति व्यभिचारः। अभिप्रायः गृहीतः वा? गृहीतः। तर्हि दोषद्वयम् अत्र प्रतिपादितम्। प्रथमः दोषः कः? व्यक्तेः आनन्त्यम्। द्वितीयः दोषः कः? व्यभिचारः इति। तद्वयमपि ग्रन्थकारः एव वदति, पश्यन्तु। ननु आनन्त्य व्यभिचाराभ्यां न व्यक्तौ व्युत्पत्तिः संभवति। अनन्ता हि व्यक्तयः। कथम् अनन्ताः? अधुना वर्तमानकाले एव भिन्नाः व्यक्तयः वर्तन्ते, तदपेक्षया भूतकालीन व्यक्तयः भाविकालीन व्यक्तयः अपि भवन्ति। तद्वदति अतीत अनागतानाम् अनेक देशवर्तिनां गवाम् इयत्तायाः, इयत्ता इत्युक्ते एतावन्त्यः एव गावः इति वक्तुं शक्यते वा लोके? இவ்வளவுதான் பசுக்கள் இருக்கு, இவ்வளவுதான் பசுமாடு இருக்கு சொல்ல முடியுமா? பூத காலத்துல இருந்தது, பவிஷ்யத்தை வரப்போறது, இப்போ இருக்கிறது எல்லாமே பார்த்தாலே கணக்கிட முடியாது. तदेव वदति किं गवाम् इयत्तायाः इयन्त्यः एव गावः वर्तन्ते इति संख्यायाः निर्णयः कर्तुं न शक्यते इत्यभिप्रायः। पङ्क्त्यर्थः गृहीतः वा? उक्त अर्थः एव स्पष्टं निरूपयति अग्रे। किंच इत्युक्ते व्यभिचार निरूपणं क्रियते। किंच शुक्लव्यक्तौ व्युत्पन्नः गोशब्दः इत्युक्ते मम पुरतः शुक्ला गौः अस्ति। अधुना अहं शिष्यं वदामि गोशब्दस्य अयमेव अर्थः इति। सः अधुना कीदृशीं व्यक्तिं पश्यति? शुक्लगां पश्यति। परन्तु अन्यत्र गत्वा कृष्णगां दृष्ट्वा गौः इति वदति। पुनः व्यक्तेः भेदः स्पष्टः अत्र। तदेव वदति किंच शुक्लव्यक्तौ व्युत्पन्नः गोशब्दः इत्युक्ते शब्द अर्थं गृहीतवान्, तयोः सम्बन्धं गृहीतवान्। शब्दार्थयोः यः सम्बन्धः तं सम्बन्धं सः शिष्यः क्व गृह्णाति? शुक्लव्यक्तौ गृह्णाति। शुक्लव्यक्तौ व्युत्पन्नः गोशब्दः कृष्णव्यक्तौ प्रयुज्यमानः। पुनः अन्यत्र गत्वा कृष्णगां दृष्ट्वा गौः इति वदति। परन्तु शब्दार्थ संबंधः क्व गृहीतः? शुक्लव्यक्तौ गृहीतः। अधुना प्रयोगं तु अन्यत्र करोति। तर्हि व्यभिचारः। कृष्णव्यक्तौ व्यक्तौ प्रयुज्यमानः स्वार्थं व्यभिचरेत् शब्दः गोशब्दः स्वार्थं व्यभिचरेत्। तत्र कथं व्युत्पत्तिः इति चेत् एवं तर्हि व्युत्पत्ति काले सा व्यक्तिः आकृत्य उपलक्ष्यताम्। पश्यन्तु, स्वार्थं व्यभिचरेत् एतावत् पर्यन्तं सिद्धान्ति पक्षतः दोषः उच्यते पूर्वपक्षस्य उपरि। तस्य उत्तरं पूर्वपक्षी कथयति एतादृशस्थले दोषवारणं कथम् इति चेत् पश्यन्तु, एतावत् पर्यन्तं पूर्वपक्षी व्यक्तिः केवलं शब्दार्थः इति अकथयत्। अधुना किं कथयति? एतादृश दोषवारणार्थं व्यभिचार दोषवारणार्थं व्यक्तेः आनन्त्य वारणार्थं च किं करोति इति चेत् शब्दस्य अर्थः न केवलं व्यक्तिः किन्तु जातिविशिष्ट व्यक्तिः। नैयायिकानां मतमिदं। तत्र कथं व्युत्पत्तिः एतादृशस्थले इति चेत् एवं तर्हि इत्युक्ते एतादृश दोषवारणार्थं व्युत्पत्तिकाले सा व्यक्तिः केवला व्यक्तिः न भासते किन्तु उपलक्ष्यताम् इत्युक्ते आकृति विशिष्टतया भासते। तदानीं तु दोषो नास्ति। पश्यन्तु, जातिविशिष्टा व्यक्तिः शब्दार्थः चेत् जातिः अपि तत्र प्रविष्टा वर्तते। अतः व्यक्तेः यद्यपि आनन्त्यम् अथापि जातेः एकत्वादेव सः दोषः वारितः भवेत् इति सः चिन्तयति।
एवमेव व्यभिचारदोषापि वारयितुं शक्यते। कथम्? अधुना शिष्यम् आहूय वदामि गोशब्दस्य एषा शुक्ला गौः अर्थः इति वदामि। सः कथं गृह्णाति? केवलं शुक्लां गां न गृह्णाति, किन्तु गोत्वविशिष्ट पदार्थं गृह्णाति। अत एव अन्यत्र गत्वा तादृश गोत्वविशिष्टः कृष्णगौः अपि भवति, सापि गौः किं गोत्वविशिष्टा एव किल, अतः व्यभिचारः न भवति। अभिप्रायः गृहीतः वा अधुना पूर्वपक्षिणः अभिप्रायः? अतः क्लेशो नास्ति इति कः कथयति? पूर्वपक्षी कथयति। इतः परं सिद्धान्तः अन्वय व्यतिरेकाभ्याम् आकृतेः शक्तिग्रहण निमित्तत्वात् शब्दार्थत्वं तस्याः एव उचितम्। अन्वय व्यतिरेकाभ्याम् इत्युक्ते सर्वत्र अस्य शब्दस्य प्रयोगे सः उपस्थितः, अस्य शब्दस्य अप्रयोगे सः नोपस्थितः इति अन्वयः व्यतिरेकः। तत्सत्त्वे तत्सत्त्वं तदभावे तदभावः इति। एवं अन्वय व्यतिरेकाभ्याम् आकृतेः शक्तिग्रहण निमित्तत्वात् एवं वक्तव्यं, शक्तिग्रहणं प्रति, शक्तिग्रहं प्रति कस्य कारणत्वं वर्तते इत्युक्ते जातेः। पूर्वपक्षिणा किम् उक्तं? शक्तिविशिष्टं गृह्णाति, शब्दस्य अर्थः गोत्वविशिष्ट गौः अर्थः इति गृह्णाति इत्येव उक्तं। तर्हि शब्देन कः अर्थः उच्यते इत्यत्र नियामकं किं भवति इत्युक्ते जातिः। तदस्ति चेत् शक्तिग्रहः भवति। सः इत्युक्ते पदार्थः गोत्रजातिः। गोत्रजातिः अस्ति चेत् शब्द अर्थयोः शक्तिग्रहः जायते, अन्यथा न जायते। केवल व्यक्तिः अर्थः चेत् शाब्दबोधः न भवति इति किल उक्तम्। जातिस्तु प्रविष्टा चेत् शाब्दबोधः भवति, अन्यथा न भवति। तर्हि शाब्दबोधकारणत्वं जातेः सिद्धम्। अयं विषयः गृहीतः वा? गृहीतः। अन्वय व्यतिरेकाभ्याम् आकृतेः जातेः शक्तिग्रहण निमित्तत्वात् कारणत्वात् शब्दार्थत्वं तस्याः एव जातेः आकृतेः उचितम्। किंच गोशब्दे उच्चारिते व्यक्तिवादिनः संशयः भवेत्। पश्यन्तु, गोशब्दः उच्चारितः चेत् एषा व्यक्तिः अर्थः वा अन्या व्यक्तिर्वा इति संशयः भवति। व्यक्तिशक्तिवादे अर्थः गृहीतः वा? गोशब्दस्य अर्थः शुक्ला गौः वा कृष्णा गौः वा इति संशयः भवति न वा? व्यक्तौ शक्तिस्वीकारे तदपि कश्चन पक्षः अस्ति किल, व्यक्तिशक्तिवादः इति। अथवा एवमपि अस्तु, गोत्वविशिष्ट शुक्ला गौः अर्थः वा गोत्वविशिष्ट कृष्णा गौः अर्थः वा इत्यपि प्रष्टुं शक्यते किल। किंच गोशब्दे उच्चारिते अत एव पश्यन्तु, अत्र जातिविशिष्ट व्यक्तिशब्दवादिनः मते इति न पृष्टं, व्यक्तिवादिनः मते इत्येव पृष्टं। किंच गोशब्दे उच्चारिते व्यक्तिवादिनः संशयः भवेत्। तस्मात् आकृतेः, कुतः आदौ व्यक्तिशक्तिवादः खण्डिते, स एव प्रथमः पूर्वपक्षः। तस्य खण्डनं क्रियते चेत् अर्धः भागः खण्डितः, व्यक्तिः न अर्थः इति। तदनन्तरं नैयायिकानां मते जातविशिष्ट व्यक्तिवादः उच्यते किल, तत्र कश्चन अन्यः नियमः अस्ति, तं नियममादाय तस्य खण्डनं क्रियते इति रीतिः वर्तते। तस्मात् आकृतेः एव अभिधेयत्वं शक्यत्वं। यदि आकृतौ अवहरणादिक्रिया न पर्यवस्येत् तर्हि व्यक्तिस्तत्र उपलक्षणीया। पश्यन्तु, मध्ये जातिविशिष्ट व्यक्तिवादिनः मतमपि खण्डनीयम् अस्ति किल, तत् किमपि नास्ति।
किं कश्चन नियमः वर्तते, विशेष्यं नाभिधा गच्छेत् क्षीणशक्तिर्विशेषणे इति कश्चन नियमः। इत्युक्ते जातिविशिष्टव्यक्तिः अर्थः इति किल उच्यते नैयायिकैः, तद् न सम्भवति। शब्दः एकम् अर्थं बोधयित्वा विराममेव एति, क्षीणशक्तिर्भवति। सः अर्थः कः इति चेत् आदौ जातौ शक्तिः, अनन्तरमेव किल व्यक्तौ विशेष्ये विशेषणे शक्तिः वक्तव्या, तदनन्तरं विशेष्ये शक्तिः वक्तव्या क्रमेण। तत्र यदि गोशब्दः गोत्वं बोधयति ततः शक्तिः क्षीणा भवति तस्य शब्दस्य, इत्युक्ते अर्थबोधनसामर्थ्यं नश्यति शब्दे। एवमस्ति किल। तर्हि कथं विशेष्ये सा शक्तिः गच्छेत्, नैव गच्छति इत्यर्थः, नैव बोधयति। तदेव अत्र नियमे उच्यते, विशेष्यं न अभिधा गच्छेत्, न बोधयेत्। कुतः? क्षीणशक्तिर्विशेषणे, विशेषणे शक्तिः समन्विता इति कृत्वा अग्रे विशेष्यं न अभिधा गच्छेत्, न बोधयति इत्यर्थः इति नियमः। अत एव अस्माभिः मीमांसकैः जातौ शक्तिः इति उच्यते, तत् प्रायोवादः, प्रायशः जातो शक्तिः इति। तर्हि अन्यत्र यत्र जातिर्नास्ति तत्र विशेषणे शक्तिः इत्युच्यते। अत एव नियमः अपि सम्यक् सङ्गच्छते। विशेष्यं नाभिधा गच्छेत् क्षीणशक्तिर्विशेषणे इत्येव उक्तं, क्षीणशक्तिर्जातौ इति नोक्तं। कुतः? यद् विशेषणं भवति तत्रैव शक्तिः, बहुत्र जातिः एव विशेषणं भवति इति कृत्वा तत्र शक्तिः, यत्र जातिर्नास्ति विशेषणमेव अस्ति तत्रैव शक्तिः। अस्माकं युक्तिः का अस्ति? विशेषणमेव बोधयति शब्दः, तदनन्तरं तस्य सामर्थ्यं नास्ति अग्रे पदार्थं बोधयितुम् इत्यत्र अस्माकं तात्पर्यम्। अयं विषयः सम्यक् गृहीतः किल? तर्हि जातो शक्तिः इति तु प्रायोवादः। अधुना कः प्रश्नः पृष्टः इत्युक्ते, यदि जातिः शक्तिः तर्हि अवहरणं वा आलम्भनं वा आनयनं वा हननं वा कथं सम्भवति तत्र इति प्रश्नः। तदानीं सिद्धान्ती किं कथयति, यदि आकृतौ अवहरणादिक्रिया न पर्यवस्येत् न समन्वियात् इत्यर्थः, तर्हि व्यक्तिः तत्र उपलक्षणीया, लक्षणया व्यक्तिः अवगन्तव्या। कुतः एवमुच्यते? अनन्यलभ्यः शब्दार्थः इति कश्चन नियमः वर्तते। यः अर्थः प्रमाणान्तरेण न लभ्यते स एव शब्दस्य अर्थः। अत्र पश्यन्तु, जातिः शब्दार्थः चेत् जातिः व्यक्तिं विना, द्रव्यं विना, आश्रयं विना न तिष्ठति इति कृत्वा अवश्यम् आश्रयम् आक्षिपति। तर्हि अर्थापत्ति प्रमाणेन आक्षेपलभ्यत्वात् व्यक्तेः शब्दार्थत्वं नास्ति। यथा अस्माभिः आख्यातार्थः कृतिः, कृतिस्तु गुणः, अतः अवश्यं द्रव्ये आश्रितम् एव भवति तत्। अतः आश्रयः कर्ता आक्षेपलभ्यः न शब्दार्थः इति उक्तम्। न्यायप्रकाशे अस्माभिः अयं विषयः पठितः। तद्वदेव अत्रापि शब्दार्थः, गोशब्दस्य अर्थः गोत्वं जातिः, सा जातिः आश्रयं विना न तिष्ठति, तस्मात् आश्रयस्य लाभः प्रमाणान्तरेण भवति। एवं प्रमाणान्तरेण ज्ञायमान पदार्थः यः अस्ति सः न शब्दार्थः भवितुमर्हति। अनन्यलभ्यः अर्थात् अन्य प्रमाणेन यः अर्थः न लभ्यते स एव शब्दार्थः। अधुना जातिः तथा अस्ति, अन्य प्रमाणेन नैव लभ्यते। पश्यन्तु, आकाशः अर्थः, सः अर्थः लब्धः चेत् अवश्यं जातिः तत्र वक्तुं शक्यते, आक्षेपेण वक्तुं शक्यते इति नियमो नास्ति। कुतः? आकाशत्वं न जातिः इति कृत्वा व्यक्तिबोधानन्तरम् आक्षेपेण शक्तिबोधः नैव जायते। किंच शक्ति ग्रहणं विना व्यक्तिबोधः एव न जायते। एवं नैयायिकैरपि नोच्यते। पूर्वपक्षी नैयायिकः वर्तते, सोऽपि तथा न वदति। आदौ शक्तिं जातो एव गृह्णाति अथवा उभयत्र मिलित्वा वा।
क्रमेण वा मिलित्वा वा उभयत्रापि तेन अङ्गीक्रियते एव। तथा च जातो शक्तिं विना कार्यं नोपपद्यते, अवश्यं तत्र शक्तिः अङ्गीकर्तव्या एव इति नियमः जातः। किञ्च अनन्यलभ्यः शब्दार्थः इति नियमेन जातिः एव अर्थः, विशेषणमेव शब्दार्थः, न तु व्यक्तिः इत्यपि अवगम्यते। तदेव अत्र वदति। तर्हि व्यक्तिस्तत्र उपलक्षणीया, किञ्च व्यक्तिः एव अर्थः शब्दार्थः इति चेत् क्वचित् दोषः अपि भवति। अस्माभिः इदमपि चिन्तनीयं, किमर्थं शास्त्रेषु एवं विवादः, अस्य शब्दस्य अयमर्थः वा, जातिः अर्थः वा, अथवा व्यक्तिः अर्थः वा, जातिविशिष्ट व्यक्तिः अर्थः वा, किमर्थम् एतादृश कोलाहलः इति चेत् तत्तत् शास्त्रानुसारेण पदार्थनिरूपणार्थम्, इत्युक्ते तस्य तस्य शास्त्रस्य निरूपणीयः विषयः वस्तु किञ्चित् भवति। इत्युक्ते नैयायिकानां लक्ष्यं किमस्ति, पदार्थनिरूपणं, तद्वारा आत्मनिरूपणम् इति। अस्माकं तु किमस्ति, वेदार्थनिर्णयः युक्तिभिः साधनीयः, तदनुकूलं किञ्चित् वक्तव्यमस्ति। अत एव एतैः जातिः अर्थः इति स्वीक्रियते, अन्यैस्तु अन्यः स्वीक्रियते, एवमेव विवादः। अतः किं चिन्तनीयम् अस्माभिः, शास्त्रेषु एवं कोलाहलः क्रियते इति न, येषां पदार्थानां निरूपणे परस्परं क्लेशो नास्ति, तेषां तु ग्रहणं तथैव क्रियते, क्लेशो नास्ति। पश्यन्तु, रूपं रसः गन्धः स्पर्शः इति गुणाः इत्युच्यन्ते, तत् तथैव गृह्यते। शब्दविषये तु गुणः इति न अङ्गीक्रियते मीमांसकैः, नैयायिकैस्तु तद् अङ्गीक्रियते। कुतः? तत्र विवादः अस्ति। इत्युक्ते अस्मिन् शास्त्रे शब्दस्य द्रव्यत्वेन ग्रहणमेव उचितं, तदेव अनुकूलं वर्तते इति कृत्वा तथा अङ्गीकुर्वन्ति। तेन किम् अवगम्यते, तत्तत् दर्शने स्वीकृतविषयनिरूपणार्थं यद् अनुकूलं भवति तत् तथैव गृह्यते। तथैव गृह्यते इत्युक्ते अन्यविरोधं कृत्वा वा गृह्यते। भवतां दर्शने शब्दः गुणः वा, मम दर्शने शब्दः द्रव्यम् इति स्वीक्रियते, तदा मम अनुकूलं, मम अपेक्षितमस्ति इति कृत्वा यत्र विवादो नास्ति तत् तथैव गृह्यते, क्लेशो नास्ति। रूपादिविषये गुणत्वम् अङ्गीक्रियते, तथैव अस्तु, ओम्, क्लेशो नास्ति। अतः विवादः इत्युक्ते बलात् क्रियते इति न मन्तव्यं, तत्तत् स्वीकृत विषयनिरूपण आनुकूल्यं सम्पादयितुमेव एवं व्यवहारः क्रियते। तर्हि अत्र अस्मिन् शास्त्रे जातिस्वीकारे उपयोगः वर्तते। तत् कथम् इति प्रदर्शयतु। पश्यन्तु, श्येनचिदं चिन्वीत इति वर्तते। श्येन शब्दस्य श्येन पक्षी अर्थः अथवा तत्र विद्यमान जातिः अर्थः वा इति प्रश्नः प्रष्टव्यः। यदि श्येन पक्षी व्यक्तिः अर्थः, तर्हि किं कर्तव्यं ज्ञायते वा? भूमौ श्येन पक्षिणं स्थापयित्वा तदुपरि अग्निः स्थापनीयः भवेत्, ज्ञायते वा? एवं भवेत्। व्यक्तिः इति अर्थः श्येन चितं चिन्वीत इति वर्तते किल। चितम् इत्युक्ते स्थण्डिलं। श्येन शब्दस्य कः अर्थः पूर्वपक्षमतानुसारेण? व्यक्ति व्यक्तिः इत्युक्ते पक्षी। तर्हि पक्षिणम् आदाय भूमौ स्थापयित्वा तदुपरि अग्निः स्थापनीयः भवति। इदम् उचितं भवति वा? यदि श्येन शब्दस्य तत् श्येनत्वं जातिः अर्थः अथवा तत्र विशेषं यदस्ति तत् अर्थः इति स्वीक्रियते, तर्हि श्येनत्वं कुत्र अन्तर्भवति तत् सदृश श्येनत्व विशिष्टः कश्चन पदार्थः तत् सादृश्ये अन्तर्भवति। अर्थः गृह्यते किल? गृह्यते। तदेव अत्र उच्यते। पश्यन्तु, श्येनचिदं चिन्वीता इत्यादौ आकृतेः एव सादृश्यप्रतियोगितया। इतोपि किञ्चित् स्पष्टं वक्तव्यम् इति चेत् एवं अर्थः वक्तव्यः। श्येन सादृश्यम् अत्र सम्पादनीयमस्ति। एवं चिन्तयतु, मया कश्चन पक्षी गृहीतः, श्येनपक्षी। तस्य पक्षिणः एकं पक्षम् इत्युक्ते रेक्कैन् सोल्लुवल्लि अद् तत् छिन्नमिति चिन्तयतु। यदि व्यक्तिसादृश्यम् अस्माभिः गृह्यते, तर्हि स्थण्डिलनिर्माण अवसरे तथैव निर्माणं कर्तव्यमित्यापद्येत।
அர்த்தா கிரஹீதா வா? வியக்தி சாதிருஷ்யத்தை எடுத்துக்கிறதா இருந்தால் இப்ப பாருங்க, ஜாதி விசிஷ்ட ஜாதி தத் ஜாதிமான் யஹ தத் சாதிருஷ்யம் அப்படின்னு எடுத்துட்டால் எல்லாத்துக்கும் பொதுவான ஒரு சொரூபம் கிடைக்கும். இதே வியக்தி சாதிருஷ்யம்னா நான் ஒரு பட்சியை கொண்டு வந்திருக்கேன், அதுக்கு ஒரு பக்கத்துல ரெக்க உடஞ்சு போயிடுது. இப்போ அந்த வியக்தி சாதிருஷ்யம் தான் நான் மனசை வாங்கிப்பேன். அதை வச்சுட்டு நான் ஸ்தண்டிலத்தை நான் தயார் பண்ணதா இருந்தால் எப்படி பண்ணிருப்பேன்? ஒரு பக்கம் ரெக்க உடஞ்ச மாதிரி பண்ணிருப்பேன். अयं विषयः अवगतः वा? यदि व्यक्तिसादृश्यं गृह्यते तर्हि मया काचन व्यक्तिः आनीता तस्याः व्यक्तेः कश्चन अवयवः छिन्नः तत् सादृश्यं क्रियते चेत् स्थण्डिलमपि तथैव भवति। इदम् उचितं भवति वा? नैव न नास्ति। अर्थः गृहीतः किल? यदि जातिसादृश्यं गृह्यते इत्युक्ते शेनत्वं जातिः तद्विशिष्ट सादृश्यं तद्विशिष्ट इत्युक्ते नैयायिकवादी इति नास्ति। शेन शब्दस्य शेनत्वम् अर्थः लक्षणया सा व्यक्तिः अर्थः अधुना सादृश्यं गृह्यते चेत् सर्वत्र या आकृतिः यत् स्वरूपं भवति तथैव सादृश्यं सम्पाद्येत. அப்படிதான் நமக்கு வேண்டியிருக்கு. अभिप्रायः गृहीतः वा? तर्हि एतादृशस्थले विशेषणमेव अर्थः इति वक्तव्यमस्ति। तदेव अत्र बोधयति। शेनचिदं चिन्वीत इत्यादौ आकृतेः एव सादृश्यप्रतियोगितया, सादृश्यप्रतियोगी इत्युक्ते पश्यन्तु, रामसदृशः लक्ष्मणः अस्ति इत्युच्यते। तर्हि सादृश्यं मध्ये अस्ति, सादृश्यस्य अनुयोगी लक्ष्मणः। किमिव अस्ति इत्युच्यते? राम इव। तर्हि रामः एव तत्र प्रतियोगी भवति। सम्बन्धस्य प्रतियोगी, सादृश्यस्य प्रतियोगी रामः, லக்ஷ்மணः அனுயோகி. நாம ஒரு சாதிருஷ்யம் சொல்றதா இருந்தால் அது நடுவுல இருக்குன்னு வச்சுப்போம். ராமனை போல லக்ஷ்மணன் இருக்கான் அப்படின்னு சொன்னா அந்த சாதிருஷ்யத்துக்கு அனுயோகி, அதாவது அந்த சாதிருஷ்யத்தை கொண்டு சேர்க்கிற இடம் லக்ஷ்மணன். யார போல இருக்கான்னு சொல்றோம்? ராமனன் போல. அப்படி ராமன் தான் பிரதியோகி इति शास्त्रे निरूप्यते। तर्हि अत्र व्यक्तिः सादृश्यप्रतियोगी चेत् अन्यथापि स्वरूपं भवेत्, जातिः चेत् तथा न भवति। अर्थः सम्यक् गृहीतः वा? किञ्च शेनचिदं चिन्वीत इत्यादौ आकृतेः एव सादृश्यप्रतियोगितया कार्यान्वयः दृश्यते, तस्मात् आकृतिः शब्दार्थः इति सिद्धान्तः। श्लोके समन्वयः प्रदर्श्यते। व्यक्तिः विरीह्यादिः शब्दार्थः आकृतिर्वा इति संशयः। विरीह्यादि व्यक्तिः एव शब्दार्थः उत जातिः आकृतिर्वा इति संशयः। क्रियान्वयात् व्यक्तिः इति पूर्वपक्षः। क्रियान्वयः व्यक्तौ एव सम्भवति, तस्मात् व्यक्तिः एव शब्दार्थः। कथमुच्यते इदं? क्रियान्वय व्युत्पत्तिवेलायां पूर्वपक्षेऽपि प्रथमः पक्षः आदौ उक्तः। किमिति? क्रियान्वयाद् व्यक्तिः शब्दार्थः इति। अनन्तरं जातिविशिष्टव्यक्तिः शब्दार्थः इत्युच्यते किल, द्वितीयः पूर्वपक्षः, नैयायिकानां मतं। तदत्र उच्यते व्युत्पत्तिवेलायाम् इत्युक्ते सम्बन्धग्रहणवेलायां, शक्तिग्रहणवेलायां जातेः अपि कारणत्वम् अस्ति इति कृत्वा आकृत्या स उपलक्ष्यते, सः पदार्थः, सा व्यक्तिः उपलक्ष्यते, सा उपलक्ष्यते, सा व्यक्तिः उपलक्ष्यते इत्युक्ते जातिविशिष्ट व्यक्तिः अर्थः इत्यभिप्रायः। पूर्वपक्षः, पूर्वपक्षद्वयमपि उक्तमत्र। व्यक्तिशक्तिवादः, जातिविशिष्टव्यक्तिवादः, द्वयमपि संग्रहेण उक्तम्। शक्तिग्रहादियुक्तिभ्यः आकृतेः अर्थता उचिता, आकृतेः एव अर्थत्वम् उचितम्। कुतः? शक्तिग्रहादियुक्तिभ्यः, शक्तिग्रहणवेलायाम् अस्यैव उपकारः वर्तते। अन्वयव्यतिरेकाभ्यां जातेः एव कारणत्वम् अस्ति। तर्हि क्रियासमन्वयः कथम् इति चेत् क्रियापर्यवसानाय
व्यक्तिस्तत्र उपलक्ष्यताम् अर्थापत्ति प्रमाणेन तस्य लाभास्तु तस्याः व्यक्तेः लाभास्तु इति उच्यते। एतावता अत्र आकृत्यधिकरणे भाट्टमतं निरूपितम्। अधुना अत्रैव अस्मिन्नेव अधिकरणे गुरुमतम् उच्यते। गवादिचोदनान्नो मा जातिव्यक्त्योरनिर्णयात् आनन्त्यव्यभिचाराभ्यां न व्यक्तिरिति निर्णयः। गवादिचोदना इत्युक्ते गाम् आनय अथवा गाम् आलभेत इत्यादि चोदना न मा प्रमाणं न भवति। कुतः? जातिः अर्थः वा व्यक्तिः अर्थः वा इति निर्णेतुं न शक्यते किल। अत एव तद्वाक्यं न प्रमाणम्। सर्वत्र एतैः अप्रामाण्यमेव पूर्वपक्षिणा निरूप्यते गुरुमते इति पूर्वपक्षः उच्यते। अनन्तरं सिद्धान्तः आनन्त्यव्यभिचाराभ्याम् व्यक्त्यानन्त्यात् एवं व्यभिचारदोषेण च न व्यक्तिः इति निर्णयः कृतः। तर्हि जातिः एव अर्थः इति निर्णयः कृतः। निर्णयो नास्ति इति कथं वक्तुं शक्यते? जातिरेव अर्थः। अतः एतादृशवाक्यानि प्रमाणान्येव इति गुरुमतम्। अत्र स्थापयामः। वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।